सर्वेभ्यः नमस्काराः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम् अनुवर्तयन्। श्री गुरुभ्यो नमः। प्रणामाः सर्वेभ्यः। ह्यः अस्माभिः किं चिन्तनं कृतम् इति चेत् तत्र अशक्तिजानुकरणः यः शब्दः वर्तते, लृतक इति शब्दः कयाचित् ब्राह्मण्या ऋतक इति वक्तव्ये लृतक इति प्रयुज्यते, तर्हि तस्य अनुकरणं यदा क्रियते, ब्राह्मणील् ऋतक इत्याह कुमारील् ऋतक इत्याह इति यदा अनुकरणं क्रियते तदा तत्र यः लकारः वर्तते तत्र अच्कार्यं भवतु इति धिया किं कर्तव्यं, लकारोपदेशः कर्तव्यः इति ह्यः विचारः कृतः। सम्यक् वा? अवगतं खलु? अत्र प्रश्नाः न सन्ति खलु? आचार्य अवगतम्। तर्हि अद्य अग्रे गच्छामः। नृत्यात् तृतीयं प्रयोजनम् उक्तमासीत्, तर्हि इदानीं प्रयोजनद्वयम् उक्तम्। किं प्रयोजनद्वयम्? एकं तु यदृच्छाशब्देषु यत्र लकारः वर्तते तत्र कार्यार्थं किं कर्तव्यं, लकारोपदेशः कर्तव्यः इति एकं प्रयोजनं। द्वितीयं प्रयोजनं किम् उक्तम्? अशक्तिजानुकरणार्थः यः लकारः तत्र कार्यार्थं लकारोपदेशः कर्तव्यः इति प्रयोजनद्वयम् उक्तम्। इतोपि तृतीयं प्रयोजनं वर्तते प्लुत्याद्यर्थम् इति। पठन्ति वा? पङ्क्तिं पठन्ति वा? वार्तिकविवरणभाष्यम्। अत्र पुटसङ्ख्या आचार्य एकं पृष्ठतः कुर्वन्ति वा? एतद् न दृश्यते आचार्य, कुत्र अस्ति? तद् आचार्य अग्रे आचार्य अग्रिमं पृष्ठं स्थापितम्। अस्तु, अहं प्लुत्याद्यर्थश्च लकारोपदेशः कर्तव्यः। के पुनः प्लुत्यादयः प्लुति द्विर्वचनस्वरिताः। क्लृप्तशिख, क्लृप्तः, प्रक्लृप्तः। प्लुत्यादिषु कार्येषु कृपेर्लत्वं सिद्धं, तस्य सिद्धत्वादच्कार्याणि न सिद्ध्यन्ति, तस्माद् लकारोपदेशः क्रियते। अस्तु, इदानीं तर्हि तत्र प्लुत्यादि इति आदिग्रहणं कृतं वर्तते। तर्हि आदि इत्यनेन केषां ग्रहणं भवति? एकं तु यत्र प्लुतः तत्र इति सम्यक्। तत्र प्लुत्यादि इति आदिशब्देन प्लुतः, द्विर्वचनं, पुनश्च स्वरितस्वरः इति त्रयाणां ग्रहणं भवति। तर्हि एतत् कार्यत्रयं कर्तव्यं यत्र इदानीं लकारः वर्तते तस्य प्लुतस्वरविधानार्थं, पुनश्च द्विवचनार्थं, पुनश्च स्वरितस्वरविधानार्थं किं कर्तव्यं, लकारोपदेशः कर्तव्यः भवति इत्यर्थः। प्लुत्याद्यर्थं लकारोपदेशः कर्तव्यः। तत्र आदि इति दलग्रहणं कृतमिति कृत्वा आदि इत्यनेन द्विवचनं पुनश्च स्वरितस्वरस्य ग्रहणं भवति। तर्हि यथा क्लृप्तशिखः इति एकम् उदाहरणमस्ति। क्लृप्तशिखः इत्यत्र गुरोरनृतोऽनन्तस्यापि एकैकस्य प्राचाम् इति एकं सूत्रं वर्तते। तेन सूत्रेण प्लुतविधानार्थं किं कर्तव्यं भवति, लकारस्य उपदेशः अपेक्षितः भवति। क्लृप्तशिखः इत्यत्र प्लुतः श्रूयमाणः अस्ति, तर्हि सः प्लुतः तदा एव सिद्ध्यति यदा लकारस्य उपदेशः भवति। लकारः यदि अस्ति तर्हि तस्य प्लुतस्वरः वक्तुं शक्यते। स च प्लुतस्वरः केन सूत्रेण इति चेत् गुरोरनृतोऽनन्तस्याप्यैकिकस्य प्राचाम् इति सूत्रमस्ति, तेन सूत्रेण विधीयते। एवमेव क्लृप्तः इत्यत्र द्विर्वचनम् इत्युक्ते द्वित्वम् इत्यर्थः। तर्हि अनचि च इत्यनेन सूत्रेण अचः परस्य यरः द्वित्वं विधीयते। प्रकृते इदानीं
लकारः यः लुकारः यः वर्तते सः अच्, तर्हि अचः परे विद्यमानः यः पकारः सः यर्वर्णः अस्ति इति कृत्वा तस्य द्वित्वं सिद्ध्यति। एवमेव प्रक्लुप्तः इति वर्तते। प्रक्लुप्तः इत्यत्र प्र इति यः निपातः वर्तते तस्य प्र इति निपातस्य निपाताः आद्युदात्ताः इत्यनेन सूत्रेण आद्युदात्तस्वरः विधीयते। अन्येषां तु अनुदात्तं पदमेकवर्ज्यम् इत्यनेन सूत्रेण अनुदात्तः भवति। तर्हि लकारस्य अनुदात्तस्वरविधानार्थं किं कर्तव्यं? लकारोपदेशः कर्तव्यः भवति। अनुदात्तं पदमेकवर्ज्यम् इत्यनेन तत्र यः लकारः वर्तते तस्य अनुदात्तः विधीयते। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन सूत्रेण पुनः लकारस्य स्वरितस्वरः भवति। तर्हि लकारस्य स्वरविधानार्थं किं कर्तव्यं? लकारोपदेशः कर्तव्यः इत्यर्थः। अवगतं वा? अवगतम्। अहमेकवारं पठामि, यदि समन्वयः न भवति तर्हि वक्तुं शक्यते। प्लुत्याद्यर्थश्च लकारोपदेशः कर्तव्यः। के पुनः प्लुत्यादयः? प्लुतिद्विर्वचनस्वरिताः, क्लृप्तशिखः, क्लृप्तः, प्रक्लृप्तः। प्लुत्यादिषु कार्येषु कृपेर्लत्वं सिद्धं। पश्यन्तु, इदानीं पूर्वत्र अस्माभिः किम् उक्तमासीत् इत्युक्ते क्लिपिस्थः एकः एव लकारः वर्तते, सः अपि असिद्धः भवति, कार्यं तु ऋकारावस्थायामेव क्रियते इति उक्तमासीत्। सम्यक् वा? यदा सूत्रम् आरब्धं तदा। इदानीं तर्हि यदा अत्र प्लुतस्वरः वा अथवा तु द्विर्वचनं वा क्रियते तदा तर्हि लत्वम् असिद्धं न वा इति चेत् न, तत्र लत्वं सिद्धमेव भवति। किमर्थम् इति चेत् प्लुतद्विर्वचनस्वरिताः ये सन्ति ते तावत् त्रिपाद्यां पठिताः सन्ति। सम्यक् वा? तर्हि तत्प्रति लत्वं सिद्धमेव भवति, असिद्धं न भवति इति कृत्वा द्वित्वा विधानसमये वा अथवा तु स्वरितविधानसमये वा तत्र लकारः सिद्धः एव इत्यतः लकारस्य एव कार्यं भवति, न तु ऋकारस्य। सम्यक् वा? अतः तर्हि किं कर्तव्यं? लकारोपदेशः अपेक्षितः एव। तदेव तत्र उच्यते, प्लुत्यादिषु कार्येषु क्लिपेः लत्वं सिद्धं, तस्य सिद्धत्वात् अच कार्याणि न सिद्ध्यन्ति। यदि लकारः न स्यात् तर्हि तस्य अच कार्याणि न स्युः, तस्माद् लकारोपदेशः क्रियते। अतः किं कर्तव्यं? लकारोपदेशः कर्तव्यः इत्यर्थः। स्पष्टं खलु? आम्, स्पष्टम्। आचार्य। अत्र एका शङ्का अस्ति। हा। प्रयोजनत्रयम् उक्तम्। एतद् केन एवं। उक्तमस्ति? भाष्यमस्ति किल? हा, सत्यं। समाधानवार्तिकम् इति हा, अस्ति। एवं। तर्हि परन्तु अयं पुनः सिद्धान्तितः पक्षः न भवति। आम्, अस्तु। स एव मम भाष्यकारणवाचेन, यतः प्रश्नः। इदं सर्वमपि अग्रे पुनः निराक्रियते। तदेव अग्रे प्रयोजनप्रत्याख्यानम् अस्ति इति सत्यं अतः सत्यम्। पृष्टवती। आम्, एवमेव। न इदं सिद्धान्तमतं न। एवं। तर्हि अवगतं वा? एकदेशिनः आमाम्। वदन्ति, वैयाकरण एकदेशिनः एवं प्रयोजनत्रयं वर्तते खलु इति तैः उच्यते तत्र। परन्तु इतः परं यत् प्रयोजनत्रयम् उक्तं तस्य प्रत्याख्यानं क्रियते। पठन्ति वा अग्रे? प्रयोजननिराकरणभाष्यम्। हम्म। नैतानि सन्ति प्रयोजनानि। हा। प्रयोजनप्रत्याख्यानवार्तिकं न्याय्यभावात् न्याय्यभावात् कल्पनं संज्ञादिषु। न्याय्य-ऋतकशब्दस्य भावात् कल्पनं संज्ञादिषु साधु मन्यन्ते, ऋतक एवासौ न लुतक इति। हा। तर्हि पश्यन्तु, एतावत्पर्यन्तं भवद्भिः यत् प्रयोजनत्रयं दर्शितं तत् प्रयोजनत्रयम् अपि न लकारोपदेशस्य इति इतः परं प्रत्येकमपि प्रयोजनं किं क्रियते? प्रत्याख्यायते। सम्यक् वा? तत्र प्रथमं यत् प्रयोजनं दर्शितमासीत् किं? यदृच्छाशब्दः वर्तते लुतक इति, तत्र अच्कार्यार्थं किं कर्तव्यं भवति? लकारोपदेशः कर्तव्यः भवति इति प्रथमम् उक्तमासीत्। सम्यक् वा? तदिदानीं निराक्रियते। कथम् इति चेत् न्याय्यभावात् कल्पनं संज्ञादिषु। न्याय्यः इत्युक्ते शिष्टैः प्रयुक्तः इत्यर्थः। शिष्टैः यः प्रयुक्तः सः एव न्याय्यः भवति, युक्तः भवति इत्यर्थः। सम्यक् वा? तर्हि न्याय्यः यः शब्दः भवति, शिष्टैः यः प्रयुक्तः, तस्य एव संज्ञादिषु कल्पनं युक्तं भवति, साधु भवति इत्यर्थः।
संज्ञादिषु तादृशस्य शब्दस्यैव विनियोगः कर्तव्यः यः न्याय्यः वर्तते अर्थात् यः शिष्टेः प्रयुक्तः वर्तते तस्य एव संज्ञादिषु विनियोगः कर्तव्यः इति वार्तिकस्य अर्थः। न्याय्यभावात् कल्पनं संज्ञादिषु अर्थात् यः ऋतकशब्दः वर्तते सः शिष्टेः प्रयुक्तः सः न्याय्यः। तर्हि शिष्टेः प्रयुक्तस्य ऋतकशब्दस्य भावात् अर्थात् सत्वात् तस्य एव संज्ञादिषु कल्पनं साधुर्भवति इत्यर्थः। सम्यक् वा? तर्हि अयं यः इदानीं शब्दः प्रकृते वर्तते सः ऋतक इत्येव शब्दः न तु लृतक इति शब्दः। सम्यक् वा? तर्हि ऋतकः एव अयं न लृतकः इति कृत्वा इदानीं तर्हि लकारः नास्ति। तर्हि लकारः नास्ति एव इति कृत्वा तत्र कार्यार्थं लकारोपदेशः न कर्तव्यः इति प्रथमं प्रयोजनं यदुक्तं तद् निराकृतं भवति अनेन। अवगतं वा? आम्। आम् आचार्य। हा तत्र ऋतक इति अस्तु अग्रिमं प्रतिपं पठन्तु अनन्तरम् अहं वदामि अर्थम्। न्यायभावादिति ऋतकशब्दः न्याय्यः कृदन्तं नाम कुर्यात् इति उक्तत्वात् ऋतिः सौत्रो धातुः ततः औणादिकः कुन् कुन् शिल्पि संज्ञयोरपूर्वस्यापि इति कुन् प्रत्ययः संज्ञादिष्विति आदिशब्देन एतद्दर्शयति जातिगुणक्रियानिमित्ता अपि शास्त्रान्विता एव प्रयोक्तव्या इति। सर्वशब्दव्युत्पत्तिपक्षे किम् अर्थवत् सूत्रेण इति चेत् शिष्टप्रयुक्तानामेव पक्षः अपि अस्ति इति ज्ञापनाय अर्थवत् सूत्रोपादानम् अनुकरणशब्दानाम् अव्युत्पन्नत्वात् तदर्थं च। हा इदानीं तर्हि अत्र प्रतिपकारेण किम् उच्यमानमस्ति इति चेत् ऋतकशब्दः एव न्याय्यः इति उच्यते। ऋतक इति शब्दः कथं सिद्ध्यति? सिद्धिः एवं वर्तते तस्य ऋति इति धातोः क्वन् शिल्पि संज्ञयोरपूर्वस्यापि इति उणादिसूत्रमेकं वर्तते। तेन सूत्रेण क्वन् इति प्रत्ययः विधीयते। ऋति क्वन् इति स्थिते ऋति इत्यत्र यः तकारादिकारः वर्तते तस्य इत्संज्ञा भवति इत्संज्ञा लोपश्च। क्वन् इत्यत्रापि ककारनकारयोः इत्संज्ञा लोपश्च। तर्हि वु इति शिष्यते ऋत वु इति स्थिते युवर्णाकौ इत्यनेन सूत्रेण वु इत्यस्य स्थाने अक इत्यादेशे ऋतक इति शब्दः सिद्ध्यति। सम्यक् वा? तर्हि अयं यः ऋतकशब्दः सः शास्त्रान्वितः वर्तते इति कृत्वा तस्यैव संज्ञादिषु कल्पनं युक्तं यतः सः एव शब्दः न्याय्यः। लृतक इति शब्दस्य एवं सिद्धिः दर्शयितुं न शक्यते, सः शास्त्रान्वितः न। तर्हि अयं यः ऋतकशब्दः वर्तते सः कृदन्तः। इदं तु ज्ञायते खलु ये उणादिप्रत्ययाः सन्ति तेषां कृदन्तत्वेन परिग्रहणं भवति। तर्हि अयं यः ऋतक इति शब्दः सः कृदन्तः वर्तते। तर्हि तत्र स्मृतावपि उक्तमस्ति किमिति कृदन्तं नाम कुर्यात्। नाम यद् नामकरणं यदा क्रियते तदा नाम कीदृशं भवेत् इति चेत् कृदन्तं नाम भवेत् इति उक्तत्वात् ऋतक इति यः शब्दः वर्तते सः एव शास्त्रान्वितत्वात् न्याय्यः इति कृत्वा तस्य एव अन्वयः भवति न तु लृतक इति शब्दस्य। स्पष्टं वा? पश्यन्तु तदेव उच्यते ऋतकशब्दः न्याय्यः कृदन्तं नाम कुर्यादिति स्मृतावुक्तत्वात् ऋतिः सौत्रो धातुः ततः औणादिकः क्वन् शिल्पि संज्ञयोरपूर्वस्यापि इति क्वन् प्रत्ययः। सम्यक् वा? अग्रे पुनः किमुक्तं संज्ञादिषु इति इत्यनेन आदिशब्देन एतद् दर्शयति। संज्ञादिषु किं ऋतकशब्दः एव न्याय्यत्वात् साधु इति तत्र उक्तं। संज्ञादिषु साधु मन्यन्ते इति आदिशब्द तत्र दलग्रहणं कृतं वर्तते। तस्य कः आशयः इति चेत् संज्ञादि तत्र संज्ञाशब्देषु पुनश्च जातिगुणक्रियाशब्दानामपि ग्रहणं भवति आदि इत्यनेन। संज्ञादि इत्यत्र संज्ञाशब्दानां जातिशब्दानां गुणशब्दानां क्रियाशब्दानां च ग्रहणं भवति इत्यर्थः। तर्हि संज्ञायां यथा शास्त्रान्वितस्य शब्दस्य प्रयोगः तथैव जातिगुणक्रिया
निमित्ताः ये शब्दाः सन्ति ते अपि शास्त्रान्विताः एव प्रयोक्तव्याः इत्यर्थः तत्र। सम्यक् वा? अग्रे पुनः तत्र किम् उक्तम् इति चेत् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति यत् सूत्रमस्ति तत्र सूत्रे पश्यन्तु इदानीं ऋतक अनन्तरं लृतक इति उभयोः प्राप्तौ न्याय्यत्वात् ऋतकशब्दस्य एव प्रयोगः कर्तव्यः इति उच्यते। तर्हि अर्थवत् सूत्रं किमर्थं वक्तव्यम्? न्याय्यत्वात् कस्य शब्दस्य प्रयोगः कर्तव्यः? ऋतकशब्दस्य एव प्रयोगः कर्तव्यः शास्त्रान्वितत्वादिति उच्यते। तर्हि अर्थवदिति सूत्रं किमर्थम्? आक्षेपः अवगतः वा? आचार्य। अतः उच्यते तत्र किमर्थम् अर्थवत् सूत्रमिति चेत् न्याय्यः इत्यनेन प्रकृते कः विवक्षितः इति चेत् प्रकृतिप्रत्ययविभागेन अन्वाख्यानं यस्य क्रियते तादृशः शब्दः स्वीकर्तव्यः इत्यर्थः। यत्र शब्देषु प्रकृतिप्रत्ययविभागः कर्तुं शक्यते, प्रकृतिप्रत्ययविभागपुरस्सरं यस्य शब्दस्य अन्वाख्यानं क्रियते तत्र किं तादृशस्यैव शब्दस्य ग्रहणं कर्तव्यम् इत्यर्थः। तर्हि अर्थवत्त्वम् अपेक्षितमिति नास्ति इदानीम्। अर्थवत्त्वं नापेक्षितं, प्रकृतिप्रत्ययविभागः यत्र क्रियते तत्र तादृशस्य शब्दस्य प्रयोगः कर्तव्यः इति भवति। परन्तु प्रकृते न्याय्यः इत्यनेन कः अर्थः स्वीकृतः? वस्तुतः न्याय्यः इत्युक्ते प्रकृतिप्रत्ययविभागः यत्र क्रियते, प्रकृतिप्रत्ययविभागपुरस्सरं यत्र शब्दस्य अन्वाख्यानं क्रियते सः शब्दः न्याय्यः इत्यनेन कथ्यते। परन्तु अत्र अस्माभिः न्याय्यः इत्यनेन सूत्रेण किं स्वीकृतं? न्याय्यः इति शब्देन किं स्वीकृतं? शिष्टेः यः प्रयुक्तः इत्यर्थः स्वीकृतः वर्तते। सम्यक् वा? प्रकृते न्याय्यः इत्यनेन शिष्टेः प्रयुक्तः शब्दः इत्यर्थः स्वीक्रियते। तर्हि शिष्टेः तु अव्युत्पन्नाः अपि शब्दाः पठिताः सन्ति, व्युत्पन्नाः अपि शब्दाः पठिताः सन्ति। सम्यक् वा? तत्र अव्युत्पन्नानां व्यावृत्त्यर्थं किं क्रियते? अर्थवत् सूत्रे अर्थवत् दलग्रहणं क्रियते। अवगतं वा? आचार्य। अर्थवत् सूत्रे किमर्थम् अर्थवत् दलग्रहणं क्रियते इति चेत् अस्माभिः प्रकृते न्याय्यशब्दस्य व्युत्पत्तिः, न्याय्यशब्दस्य कः अर्थः स्वीक्रियते इति चेत् शिष्टेः प्रयुक्तः शब्दः न्याय्यः इत्यर्थः अत्र उक्तः वर्तते। तर्हि शिष्टेः तावद् अव्युत्पन्नाः अपि शब्दाः पठिताः, व्युत्पन्नाः अपि शब्दाः पठिताः सन्ति। तर्हि अव्युत्पन्नानां व्यावृत्त्यर्थं किं क्रियते? अर्थवत् सूत्रे अर्थवत् इति दलग्रहणं क्रियते। तदेव तत्र अग्रे लिख्यते सर्वशब्दव्युत्पत्तिपक्षे किम् अर्थवत् सूत्रेण इति चेत् अर्थात् व्युत्पत्तिपक्षे किमर्थम् अर्थवत् सूत्रम् अपेक्षितम् इति चेत् शिष्टप्रयुक्तानामेव अव्युत्पत्तिपक्षः अपि अस्ति इति ज्ञापनाय अर्थवत् सूत्रोपादानम्। अनुकरणशब्दानाम् अव्युत्पन्नत्वात् तदर्थं च ये अनुकरणीभूताः शब्दाः सन्ति ते शब्दाः अपि अव्युत्पन्नाः एव। तर्हि तेषां व्यावृत्त्यर्थमपि किं कर्तव्यम्? अर्थवत् सूत्रम् अपेक्षितमेव इत्यर्थः। एतावत् स्पष्टम्? आम् आचार्य। अत्र एका शङ्का अस्ति। तर्हि ये अव्युत्पन्नाः शब्दाः तेषां प्रातिपदिकत्वं उणादिसूत्रात् वा केन गृह्यते? किं किं न ज्ञातम्? इत्युक्ते ये व्युत्पन्नाः शब्दाः तेषां तु अर्थवत् इति शब्देन ग्रहणं भवति इति मया ज्ञातम्। तर्हि ये अव्युत्पन्नाः तेषां ग्रहणं केन भवति? यतोहि ते केवलम् अव्युत्पन्नाः अपि उणादि शब्दाः एव भवन्ति ते। अस्तु, तर्हि उणादित्वात् वा तेन तेषां कृदन्तत्वं तेषां कृदन्तत्वं वर्तते। आम्, कृतसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकत्वं सिद्ध्यति तस्य। अस्तु, तर्हि ये अन्ये कृतप्रत्ययाः तेषु एव ये कुन् प्रत्ययः अस्ति न, तस्यापि ग्रहणं तत्र एव भवति। कुन् प्रत्ययः उणादिप्रत्ययः। तर्हि उणादयः ये सन्ति ते सर्वेपि कृत्वेन परिगृह्यन्ते। अस्तु, अतः तस्य कृदन्तत्वम् आगतम् इदानीम्। आमां, तर्हि कृतदितिसमासाश्च इत्यनेन एव। एवमेवं सत्यम्। अवगतं, स्पष्टमाचार्य, धन्यवादः। एतावत् स्पष्टम् इति भावयामि। अग्रिमं पठन्ति वा? व्याख्यान्तरभाष्यम्।
अपर आह न्याय्य ऋतकशब्दः शास्त्रान्वितः अस्ति सः कल्पयितव्यः साधुः संज्ञादिषु ऋतक एवासौ न लुतकः। इतः परं एतावत्पर्यन्तम् एकः पक्षः उक्तः। इतः परं किञ्चित् व्याख्यान्तरं क्रियते। कश्चन इतोपि एकः किं वदति इति चेत् ऋतक अनन्तरं लुतक इत्यनयोर्मध्ये शास्त्रान्वितः तावद् ऋतकः एव इति कृत्वा तस्यैव स्वीकारः तत्र कर्तव्यः। ऋतकस्य किं ऋतक इत्यनेन शब्देन ऋतकशब्दस्य निवृत्तिः भविष्यति। किमर्थमिति चेत् ऋतकशब्दः शास्त्रान्वितः वर्तते। तर्हि यः शास्त्रान्वितः ऋतकशब्दः सः अशास्त्रान्वितं ऋतकशब्दं निवर्तयति। सम्यक् वा? अतः किम् अस्मिन् पक्षे इदानीं पश्यन्तु, पूर्वपक्षे एतावत्पर्यन्तं यः पक्षः निरूपितः तत्र किमुक्तं तैः इत्युक्ते ऋतकशब्दः नास्ति, ऋतकशब्दः एव वर्तते इति तैः प्रतिपादनं कृतं वर्तते एतावत्पर्यन्तम्। किमर्थम् इत्युक्ते ऋतकशब्दः एव शास्त्रान्वितः इति कृत्वा सः एव संज्ञादिषु विनियुज्यते। तर्हि ऋतक इति शब्दः नास्ति एव इदानीं। परन्तु अस्मिन् पक्षे किम् उच्यते इत्युक्ते ऋतक अनन्तरं ऋतकशब्दो वर्तेते, परन्तु तत्र शास्त्रान्वितः शब्दः कः इति चेत् ऋतकशब्दः एव। अतः शास्त्रान्वितः ऋतकशब्दः इति कृत्वा तस्यैव स्वीकारः कर्तव्यः, न तु ऋतकशब्दस्य इति भेदः वर्तते। अत्र कश्चन भेदः गृहीतः वा? प्रथमपक्षे किं निरूपितम् इत्युक्ते ऋतक इत्येव शब्दः वर्तते, लुतकशब्दः नास्ति। सम्यक् वा? परन्तु इदानीं किम् उच्यमानमस्ति इत्युक्ते ऋतकलुतकशब्दौ वर्तेते, परन्तु तत्र शास्त्रान्वितः तावद् ऋतकशब्दः इति कृत्वा तस्यैव संज्ञादिषु प्रयोगः कर्तव्यः इति इदानीम् उच्यमानम्। भेदः अवगतः वा? भेदः तु बहु सूक्ष्मः अस्ति आचार्य, तर्हि न स्पष्टतया अवगतमस्ति भेदः। पश्यन्तु, अवगतः। भेदः सत्यं सूक्ष्मः भेदः वर्तते। प्रथमपक्षे तैः किं निरूपितमासीत् एतावत्पर्यन्तम् इत्युक्ते ऋतकशब्दः एव न्याय्यः शास्त्रान्वितः वर्तते, लुतक इति शब्दः नास्ति। सम्यक् वा? तर्हि ऋतक इति शब्दः एकः एव वर्तते इति कृत्वा सः एव संज्ञादिषु विनियुज्यते। इदानीं किम् उच्यमानमस्ति, व्याख्यान्तरं क्रियमाणं तत्र इत्युक्ते ऋतकशब्दः अपि वर्तते, लुतकशब्दोऽपि वर्तते, परन्तु तत्र कः स्वीक्रियते इति चेत् शास्त्रान्वितः तावद् ऋतकशब्दः इति कृत्वा सः एव स्वीक्रियते, लुतकशब्दः न स्वीक्रियते इति इदानीम् उच्यमानम्। प्रथमपक्षे लुतकशब्दस्य सत्त्वं नास्ति इति उच्यते, अधुना लुतकशब्दोऽपि वर्तते इति उच्यमानम् इति भेदः। किन्तु आचार्य एकवारं न्यायपक्षे ऋतकशब्दः नास्ति इति मन्तव्यं चेत् पुनः एतादृशशङ्का किमर्थम् उत्पाद्यते यत् ऋतकशब्दः अपि अस्ति इति? शङ्का न उत्पाद्यमाना अस्ति। कस्यचित् मतम् एवं वर्तते, एतु कश्चन किं स्वीकरोति, लुतकशब्दस्यापि सत्त्वं स्वीकरोति। सः लुतकशब्दः अस्ति, भवतु नाम, तेन कापि हानिः नास्ति, सः संज्ञादिषु तु परन्तु न विनियुज्यते इति अपरस्य मतम्। मतभेदः अस्ति अत्र। कैश्चित् किम् उच्यते, अवगतं वा? प्रदीपं पठन्ति वा? अपरः आह इति पूर्वमेवम् उक्तं ऋतकशब्दः एव न्याय्यत्वाद् अनियोक्तव्यः न तु लुतकशब्दः। नियोक्तव्यः। नियोक्तव्यः। अस्तु। नियोक्तव्यः न तु लुतकशब्दः इति। इदानीं तु ऋतकशब्दस्यैव अपभ्रंशः अशक्तिजत्वात् लुतकशब्दः इत्युच्यते। अवगतं वा? पश्यन्तु, अत्र तदेव उच्यमानमस्ति, ऋतकशब्दः तत्र न्यायः वर्तते इति कृत्वा तस्यैव नियुक्तिः कर्तव्या, न ऋतकशब्दस्य। परन्तु इदानीम् अत्र किम् उच्यमानमस्ति इति चेत् ऋतकशब्दः यः वर्तते तस्यैव अपभ्रंशत्वेन ऋतकशब्दः प्रयुज्यते अशक्तिजत्वात् इति इदानीम् उच्यमानमस्ति। तर्हि ऋतकशब्दः वर्तते इति जातम्। किन्तु अशक्तिजत्वात् इत्युक्ते किम् आचार्य? अशक्तिजत्वात् इत्युक्ते तदेव अशक्तिजानुकरणः इति अस्माभिः उक्तमासीत्। तत्र कयाचित् ब्राह्मण्या किं क्रियते, दन्तस्थाने मूर्धास्थाने उच्चारणीये दन्तस्थाने उच्चारणं क्रियते, सा एव अशक्तिः।
उत्पत्तिस्थानम् अशक्त्या भिद्यते इत्यर्थः तत्र। उत्पत्तिस्थानं किन्तु शाब्दबोधः तु स्वीकृतमस्ति खलु मम पुनः शङ्का तादृशी एव न अवगतम्। अपभ्रंशे अपि अपभ्रंशे अपि शक्तिः वर्तते इति तु वैयाकरणैः स्वीकृतः न आचार्य इति शक्तिः अपभ्रंशे वर्तते शक्तिः अपभ्रंशे कियत् पर्यन्तं शक्तिः अस्ति यावत् पर्यन्तं साधुशब्दस्य ज्ञानम् अस्मभ्यं न भवति तावत् पर्यन्तं वयं किं भावयामः, वयं न जानीमः सः अपभ्रंशः इति। सम्यक् वा? अतः किन्तु तेन अस्यापि ज्ञानं निराकरणं भविष्यति। कृतमस्ति न आचार्य किं किम्? अस्यापि निराकरणं कृतमस्ति न आचार्य तत्र यत् यावत्पर्यन्तं साधुशब्दं न जानीमः तावत्पर्यन्तम् अपभ्रंशशब्दस्य असाधुत्वं न एवम् एवं सत्यं मन्तव्यम् इति सत्यं सत्यं। परन्तु इदानीं तु अत्र ज्ञातं खलु ऋतकशब्दः एव साधुः इति। आम् अतः ऋतकशब्दः एव प्रयुज्यते, ऋतकशब्दस्य पुनः प्रयोगः न क्रियते। अस्तु अस्तु आचार्य परन्तु सः वर्तते, हा वर्तते अपभ्रंशत्वेन आम् वर्तते। लोके वर्तते मृतकशब्दः एवम् अपभ्रंशत्वेन वर्तते सः। अस्तु एतावत् तर्हि अस्तु स्पष्टम् इति भावयामि अहं। तर्हि पश्यन्तु, इदानीं प्रथमं यद् प्रयोजनमुक्तमासीत् तद् निराकृतं भवति। नास्ति एव इदानीं मृतकशब्दः। तस्मात् किं न कर्तव्यमस्ति, लतकशब्दः न प्रयुज्यते इति कृत्वा तत्र कार्यार्थं लकारोपदेशः न अपेक्षितः इति प्रथमं यत् प्रयोजनमुक्तमासीत् तद् निराकृतम्। एतावत् स्पष्टमिति भावयामि। एतावत् भवतु अद्य, अग्रिमं श्वः अनुवर्तयामः। अत्र किमपि प्रष्टव्यं नास्ति खलु? न आचार्य नास्ति। एकवारं श्रुत्वा श्रुत्वा अध्ययनं कृत्वा पृच्छामि आचार्य पुनः श्रवणं करोमि अस्तु तर्हि अस्तु अत्र धन्यवादः आचार्य समापयामः अद्य। पुनः समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुणम्।